अथ 75तमः सर्गः। दीर्घकालात् समुत्थाय संज्ञाम् लब्ध्वा स वीर्यवान् नेत्राभ्यामश्रुपूर्णाभ्याम् दीनामुद्वीक्ष्य मातरम् सोमात्यमध्ये भरतो जननीमभ्यकुत्सयत् राज्यम् न कामये जातुमन्त्रयेनापि मातरम् अभिषेकम् न जानामि यो भूद्राज्ञा समीक्षितः विप्रकृष्टे ह्यहम् देशे शत्रुघ्नसहितो भवम् वनवासम् न जानामि रामस्याहम् महात्मनः विवासनम् च सौमित्रे सीतायाश्च यथाभवत् तथैव क्रोशतस्तस्य भरतस्य महात्मनः कौसल्या शब्दमाज्ञाय सुमित्राम् चेदमब्रवीत् आगतः क्रूरकार्याय कैकेय्या भरतः सुतः तमहम् द्रष्टुमिच्छामि भरतम् दीर्घदर्शिनम् एवमुक्त्वा सुमित्राम् ताम् विवर्णवदनाकृशा प्रतस्थे भरतो यत्र वेपमाना विचेतना स तु राजात्मजश्चापि शत्रुघ्नसहितस्तदा प्रतस्थे भरतो येन कौसल्याया निवेशनम् ततः शत्रुघ्नभरतो कौसल्याम् प्रेक्ष्य दुःखितौ पर्यश्वजेताम् दुःखार्ताम् पतिताम् नष्टचेतनाम् रुदन्तौ रुदति दुःखात् समेत्यार्या मनस्विनी भरतम् प्रत्युवाचेदम् कौसल्या भृशदुःखिता इदम् ते राज्यकामस्य राज्यम् प्राप्तमकण्टकम् सम्प्राप्तम् बत कैकेय्या शीघ्रम् क्रूरेण कर्मणा प्रस्थाप्य चीरवसनम् पुत्रम् वेवनवासिनम् कैकेयीकम् गुणम् तत्र पश्यति क्रूरदर्शिनी क्षिप्रम् मामपि कैकेयी प्रस्थापयितुमर्हति हिरण्यनाभो यत्रास्ते सुतो मे सुमहायशाः अथवा स्वयमेवाहम् सुमित्रानुचरा सुखम् अग्निहोत्रम् पुरस्कृत्य प्रस्थास्ये यत्र राघवः कामम् वा स्वयमेवाद्य तत्र माम् नेतुमर्हसि यत्रासौ पुरुषव्याघ्रस्तप्यते मे सुतस्तपः इदम् हि तव विस्तीर्णम् धनधान्यसमाचितम् हस्त्यश्वरथसम्पूर्णम् राज्यम् निर्यातितम् तया इत्यादि बहुभिर्वाक्यैः क्रूरैः सम्भर्त्सितो नघः विव्यथे भरतोऽतीव व्रणेतुद्येव सूचिना पपातचरणौ तस्यास्तदा सम्भ्रान्तचेतनः विलप्य बहुधा संज्ञो लब्धसंज्ञस्तदाभवत् एवम् विलपमानाम् ताम् प्राञ्जलिर्भरतस्तदा कौसल्याम् प्रत्युवाचेदम् शोकैर्बहुभिरावृता आर्ये कस्मादजानन्तम् गर्हसे मामकल्मषम् विपुलाम् च मम प्रीतिम् स्थिताम् जानासि राघवे कृतशास्त्रानुगा बुद्धिर्मा भूत्तस्य कदाचन सत्यसन्धः सताम् श्रेष्ठो यस्यार्योऽनुमते गतः प्रैष्यम् पापीयसाम् यातु सूर्यम् च प्रतिमेहतु हन्तु पादेन गाः स्वप्ता यस्यार्योऽनुमते गतः कारयित्वा महत्कर्म भर्ता भृत्यमनर्थकम् अधर्मो योऽस्य सोऽस्यास्तु यस्यार्योऽनुमते गतः परिपालयमानस्य राज्ञो भूतानि पुत्रवत् ततस्तु दृह्यताम् पापम् यस्यार्योऽनुमते गतः बलिषड्भागमुद्धृत्य नृपस्यारक्षितुः प्रजाः अधर्मो योऽस्य सोऽस्यास्तु यस्यार्योऽनुमते गतः संश्रुत्य च तपस्विभ्यः सत्रे वै यज्ञदक्षिणा ताम् चापलताम् पापम् यस्यार्योऽनुमते गतः हस्त्यश्वरथसम्बाधे युद्धे शस्त्रसमाकुले मास्मकार्षीत् सताम् धर्मम् यस्यार्योऽनुमते गतः उपदिष्टम् सुसूक्ष्मार्थम् शास्त्रम् यत्नेन धीमता स नाशयतु दुष्टात्मा यस्यार्योऽनुमते गतः मा च तम् व्यूढबाह्वंसम् चन्द्रभास्करतेजसम् द्राक्षीद्राज्यस्थमासीनम् यस्यार्योऽनुमते गतः
पायसम् कृसरम् छागम् वृथा सोऽश्नातु निर्घृणः गुरूंश्चाप्यवजानातु यस्यार्योऽनुमते गतः गाश्च स्पृशतु पादेन गुरून् परिवदेत च मित्रे द्रुह्येत सोऽत्यर्थम् यस्यार्योऽनुमते गतः विश्वासात् कथितम् किञ्चित् परिवादम् मिथः क्वचित् विवृणोतु स दुष्टात्मा यस्यार्योऽनुमते गतः अकर्ता च कृतज्ञश्च त्यक्तात्मा निरपत्रपः लोके भवतु विद्विष्टो यस्यार्योऽनुमते गतः पुत्रैर्दासैश्च भृत्यैश्च स्वगृहे परिवारितः स एको मृष्टमश्नातु यस्यार्योऽनुमते गतः अप्राप्य सदृशाम् दाराननपत्यः प्रमीयताम् अनवाप्य क्रियाम् धर्म्याम् यस्यार्योऽनुमते गतः मात्मनः सन्ततिन्द्राक्षीत् स्वेषु दारेषु दुःखितः आयुः समग्रमप्राप्य यस्यार्योऽनुमते गतः राजस्त्रीबालवृद्धानाम् वधे यत्पापमुच्यते भृत्यत्यागे च यत्पापम् तत्पापम् प्रतिपद्यता लाक्षया मधुमांसेन लोहेन च विषेण च सदैव बिभ्रूयाद्भृत्यान् यस्यार्योऽनुमते गतः सङ्ग्रामे समुपोढे च शत्रुपक्षभयङ्करे पलायमानो वध्येत यस्यार्योऽनुमते गतः कपालपाणिः पृथिवीमठताम् चीरसंवृतः भिक्षमाणो यथोन्मत्तो यस्यार्योऽनुमते गतः मद्यप्रसक्तो भवतु स्त्रीष्वर्क्षेषु च नित्यशः कामक्रोधाभिभूतश्च यस्यार्योऽनुमते गतः मास्य धर्मे मनो भूयादधर्मम् स निषेवताम् अपात्रवर्षी भवतु यस्यार्योऽनुमते गतः सञ्चितान्यस्य वित्तानि विविधानि सहस्रशः दस्युभिर्विप्रलुप्यन्ताम् यस्यार्योऽनुमते गतः उभे सन्ध्येशयानस्य यत्पापम् परिकल्प्यते तच्च पापम् भवेत्तस्य यस्यार्योऽनुमते गतः यदग्निदायके पापम् यत्पापम् गुरुतल्पगे मित्रद्रोहे च यत्पापम् तत्पापम् प्रतिपद्यताम् देवतानाम् पितॄणाम् च मातापित्रोस्तथैव च मास्मकार्षीत् स शुश्रूषाम् यस्यार्योऽनुमते गतः सताम् लोकात् सताम् कीर्त्यात् सज्जुष्टात् कर्मणस्तथा पश्यतु क्षिप्रमद्यैव यस्यार्योऽनुमते गतः अपास्य मातृशुश्रूषामनर्थे सोऽवतिष्ठताम् दीर्घबाहुर्महावक्षा यस्यार्योऽनुमते गतः बहुभृत्यो दरिद्रश्च ज्वररोगसमन्वितः समायात् सततम् क्लेशम् यस्यार्योऽनुमते गतः आशामाशम् समानानाम् दीनानामूर्ध्वचक्षुषा अर्थिनाम् वितथाम् कुर्याद् यस्यार्योऽनुमते गतः मायया रमताम् नित्यम् पुरुषः पिशुनो शुचिः राज्ञो भीतस्त्वधर्मात्मा यस्यार्योऽनुमते गतः ऋतुस्नाताम् सतीम् भार्याम् ऋतुकालानुरोधिनीम् अतिवर्तेत दुष्टात्मा यस्यार्योऽनुमते गतः विप्रलुप्तप्रजातस्य दुष्कृतम् ब्राह्मणस्य यत् तदेतत्प्रतिपद्येत यस्यार्योऽनुमते गतः ब्राह्मणायोद्यताम् पूजाम् विहन्तु कलुषेन्द्रियः बालवत्साम् च गाम् दोग्धु यस्यार्योऽनुमते गतः धर्मदारान् परित्यज्य परदारान् निषेवताम् त्यक्तधर्मरतिर्मूढो यस्यार्योऽनुमते गतः पाणीयदूषके पापम् तथैव विषदायके यत्तदेकः स लभताम् यस्यार्योऽनुमते गतः तृषार्तम् सति पानीये विप्रलम्भेन योजयन् यत्पापम् लभते तत्स्याद् यस्यार्योऽनुमते गतः भक्त्या विवदमानेषु मार्गमाश्रित्य पश्यतः तेन पापेन युज्येत यस्यार्योऽनुमते गतः एवमाश्वासयन्नेव दुःखार्तोऽनुपपातः
विहीनाम् पतिपुत्राभ्याम् कौसल्याम् पार्थिवात्मजः तदा दंशपथैः कष्टैः शपमानमचेतनम् भरतम् शोकसन्तप्तम् कौसल्या वाक्यमब्रवीत् मम दुःखमिदम् पुत्र भूयः समुपजायते शपथैः शपमानो हि प्राणानुकरुणस्सि मे दिष्ट्या न चलितो धर्मादात्मा ते सह लक्षणः वत्स सत्यप्रतिज्ञो हि सताम् लोकानवाप्स्यसि इत्युक्त्वा चाङ्कमानीय भरतम् भ्रातृवत्सलम् परिष्वज्य महाबाहुम् रुरोद भृशदुःखिता एवम् विलपमानस्य दुःखार्तस्य महात्मनः मोहाच्च शोकसंरम्भात् बभूव लुलितम् मनः लालप्यमानस्य विचेतनस्य प्रणष्टबुद्धेः पतितस्य भूमौ मुहुर्मुहुर्निश्वसतश्च दीर्घम् सा तस्य शोकेन जगाम रात्रिः इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये अयोध्याकाण्डे 75तमः सर्गः।